श्रीगुरुभ्यो नमः। जननीं शारदां देवीं रामकृष्णं जगद्गुरुं पादपद्मे तयोः श्रित्वा प्रणमामि मुहुर्मुहुः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। पुरतः विद्यमानान् पूज्यान् महाराजान् ब्रह्मचारिणः विदुषः आचार्यान् अन्यान् श्रेष्ठान् ज्येष्ठान् प्रणम्य अस्य संस्कृतसप्ताहस्य तृतीये दिवसे प्रदत्तं किरातार्जुनीय महाकाव्य परिचयः इति विषयं यथामति संक्षेपेण प्रस्तौमि। तत्र आदौ महाकाव्यस्य स्वरूपं न ज्ञायते चेत् किरातार्जुनीयं महाकाव्यमस्ति इति वक्तुं न शक्यते। अतः आदौ किरातार्जुनीय महाकाव्यस्य स्वरूपं ज्ञेयं भवति। किं नाम महाकाव्यमिति चेत् कश्चित् काव्यप्रकारः। काव्यं काव्यं च लोकत्र वर्णना निपुणस्य कवेः कर्म। तच्च काव्यं श्रव्यदृश्यभेदेन द्विधा विभक्तमस्ति। पुनः श्रव्यकाव्यमपि पद्यगद्यचम्पूभेदेन त्रिधा विभक्तं। महाकाव्यं पद्यकाव्यस्य एव प्रभेदः अस्ति। तस्य महाकाव्यस्य स्वरूपं साहित्यदर्पणकारस्य कविराज विश्वनाथस्य मते स्वरूपम् उच्यते। सर्गबन्धौ महाकाव्यं नाम महाकाव्यस्य अध्यायः सर्गपदेन करणीयः अस्ति। ततः परमस्ति तत्रैकौ नायकः सुरः नाम महाकाव्यस्य नायकः कश्चित् धीर उदात्तगुणान्वितः सुरः स्यात्। यथा कुमारसम्भवे कार्तिकेयः, शिशुपालवधे अर्जुनः, अथवा सद्वंशः क्षत्रियो वापि धीरोदात्तगुणान्वितः, अथवा कश्चित् सत्कुलीनः क्षत्रियः राजा अपि नायकः भवितुमर्हति। यथा किरातार्जुनीये अर्जुनः एकवंशभवा भूपा कुलजा बहवोऽपि वा, अथवा एकस्मिन्नेव कुले उत्पन्नाः बहवः राजानः अपि नायकाः भवितुमर्हन्ति। यथा रघुवंशे दिलीपादयः। ततः परमस्ति रसः। महाकाव्ये रसः कीदृशः भवेत् इति चेत् शृङ्गारवीरशान्तानाम् एकोऽङ्गी रसः इष्यते। अर्थात् शृङ्गारवीरशान्तानां मध्ये एकः अङ्गीरसः भवेत्, अन्ये रसाः तस्य अङ्गभूताः भवेयुः। यथा नाटके पञ्चसन्धयः भवन्ति तथैव महाकाव्येपि पञ्चसन्धयः भवेयुः। वृत्तं नाम कथावस्तु कथं स्यात् महाकाव्ये इति चेत् इतिहासोद्भवं वृत्तम् अन्यत् वा सज्जनाश्रयम्। महाकाव्यस्य कथावस्तु इतिहासप्रसिद्धम् अथवा सज्जनानां चरित्राश्रितं भवेत्। ततः परं पुरुषार्थः। चत्वारस्तस्य वर्गाः स्युः तेषु एकञ्च फलं भवेत्। शास्त्रादिषु धर्मार्थकाममोक्षाख्याः ये चत्वारः पुरुषार्थाः प्रतिपादिताः, तत्र एकः पुरुषार्थः मुख्यं भवेत्। अन्ये पुरुषार्थाः तत्र वर्णिताः भवेयुः, परन्तु प्राधान्येन एकः एव भवेत्। मङ्गलाचरणम् आदौ नमस्क्रियाशीर्वा वस्तुनिर्देशः एव वा क्वचिन्निन्दाखलादीनां शताञ्च गुणकीर्तनं। नमस्कारात्मकं आशीर्वादात्मकं वस्तु निर्देशात्मकं च त्रिविधं मंगलं भवति इति शास्त्रेषु प्रसिद्धमस्ति। तत् महाकाव्येपि भवति। यथा नमस्कारात्मकं रघुवंशे अस्ति, पुनः आशीर्वादात्मकं मुद्राराक्षसे अस्ति, वस्तु निर्देशात्मकं शिशुपालवधे। क्वचिन्निन्दाखलादीनां शताञ्च गुणकीर्तनं। महाकाव्ये मंगलाचरणे कदाचित् खलादीनां निंदा, पुनः सज्जनानां गुणकीर्तनमपि दृश्यते। छन्दः कीदृशं छन्दः भवेत् इति चेत् एकवृत्तमयैः पद्यैः अवसाने अन्यवृत्तकैः। नाम एकस्मिन् सर्गे एकप्रकारकछन्दः एव दृश्येत। सर्गस्य अन्ते अन्येन छन्दसा तत्पद्यं रचितं भवेत्। यथा किरातार्जुनीये वंशस्थछन्देन प्रथमः सर्गः रचितः, अन्तिमं पद्यं मालिनी छन्दसा विरचितमस्ति। सर्गः नातिशल्पा नातिदीर्घा सर्गा अष्टाधिका इह।
नातिशल्पः नाम एकस्मिन् सर्गे न्यूनातिन्यूनाः विंशतिः श्लोकाः भवेयुः, अधिकाधिकाः 300 श्लोकाः भवेयुः। एकस्मिन् महाकाव्ये न्यूनातिन्यूनाः 8 सर्गाः भवेयुः। ततः परं कथयति नानावृत्तमय क्वापि सर्गः कश्चन दृश्यते, अर्थात् एकस्मिन् सर्गे बहूनां छन्दसां प्रयोगः दृश्यते। यथा किरातार्जुनीयस्य पंचमे सर्गे बहूनां छन्दसां प्रयोगः अस्ति। ततः परमस्ति सन्ध्या सूर्येन्दु रजनी प्रदोषध्वान्त वासराः प्रातर्मध्याह्न मृगया शैलऋतु वनसागराः संभोग विप्रलम्भौ च मुनिस्वर्गपुराध्वराः रणप्रयाण उपयम मंत्रपुत्रो दयादयः वर्णनीया यथा योगम सांगोपांगो अमी यः। संध्यादीनां वर्णनं महाकाव्ये यथास्थानं सप्रसंगं कर्तव्यं भवति। तत्र एकः नियमः अधिकः अस्ति, संभोग विप्रलम्भौ इति शृङ्गारस्य भेदो वर्तते। तत् काव्यं शान्तरस प्रधानं वा भवतु वीररस प्रधानं वा भवतु यद् वा भवतु शृङ्गाररसस्य वर्णनं कर्तव्यमेव। तस्मात् किरातार्जुनीये पंचम सर्गे वीररस प्रधाने किरातार्जुनीये पंचम सर्गे शृङ्गाररसस्य वर्णनं दृश्यते। यदा अर्जुनः इन्द्रकीलपर्वतं प्रति गच्छति तदा द्रौपदी विप्रलम्ब शृङ्गारस्य वर्णनं करोति इति। ततः परं काव्यस्य महाकाव्यस्य नाम कथं स्यात्? तदा कथयति कवेः वृत्तस्य वा नाम्ना नायकस्य इदरस्य वा, अर्थात् कवेः नाम्ना वस्तुनः नाम्ना कथावस्तुनः नाम्ना नायकस्य नाम्ना वा महाकाव्यस्य नाम कर्तव्यमस्ति। कवेः नाम्ना भट्टिकाव्यमस्ति, कथावस्तुनः नाम्ना शिशुपालवधं, पुनः नायकस्य नाम्ना किरातार्जुनीयम्। ततः परं कथयति प्रतिसर्गं नाम भिन्नं भवति, प्रतिसर्गं भिन्नं भिन्नं नाम भवति। तत्र सर्गे प्रतिपादितां कथाम् आधारीकृत्य तस्य सर्गस्य नाम कर्तव्यं भवति। यथा सम्पूर्णस्य महाकाव्यस्य नाम एकं भवति, प्रतिसर्गं भिन्नं भिन्नं नाम भवति। उपरिक्ताः अत्र उपरिक्ताः प्रतिपादिताः सर्वेपि आवश्यक नियमाः किरातार्जुनीय दृष्टत्वात् किरातार्जुनीय महाकाव्यम् इति संगच्छते। अस्य महाकाव्यस्य रचयिता अस्ति महाकविः भारविः। समग्र संस्कृत वाङ्मये किरातार्जुनीयं सर्वान् अतिशय्य देदीप्यते इत्यत्र नास्ति सन्देहः। एकमेव काव्यं विरच्य महाकवि कोटौ स्वनाम विलिख्य तां कोटिम् एव अलङ्कृतवन्तः इमे कवयः। यद्यपि एकश्चन्द्र तमो हन्ति न च तारा शतैरपि इत्यादि सुभाषितवचनम् एतेन दृढं भवति। यद्यपि अद्यापि तत्तुल्य कवेर अभावात् अनामिका स्वार्थवती बभूव इति कालिदासस्तुतिः क्रियते, तथापि सविजयतां रविकीर्तिः कविताश्रितः कालिदास भारवी कीर्तिः इति ऐल्होल शिलालेखे द्वयोः महाकाव्योः युगपत् उल्लेखात् अयं भारविः कालिदासतुल्यः अस्ति इति अनुमातुं शक्यते। दुर्भाग्यस्य विषयः कालिदासादिवत् अस्यापि महाकवेः देशकाल विषये निश्चितं किमपि प्रमाणं नास्ति। महाकवेः कालिदासस्य कथनशैल्याः तथ्यप्रकाशनशैल्याश्च प्रभावः अस्य काव्ये दृश्यत्वात् अयं कविः कालिदासपरवर्ती इति अनुमातुं शक्यते। पुनः माघः सर्वथा भारविना प्रभावितः आसीत् इति माघरचितस्य शिशुपालवधस्य अध्ययनेन एव ज्ञायते। तस्मात् भारविः माघ पूर्ववर्ती अस्ति इति ज्ञातुं शक्यते। पुनः वामन जयादित्यौ स्वकृतकाशिकायां किरातार्जुनीय महाकाव्यस्य पद्यम् उद्धृतवन्तौ, अतः ताभ्यां पूर्वः अयमस्ति इति अपि निश्चितं भवति। पुनः स विजयतां रविकीर्तिः कविताश्रित कालिदास भारवी कीर्तिः
इयं पंक्तिः ऐहोल शिलालेखे प्राप्यते। अस्य शिलालेखस्य कालः अस्ति 34 षट्शततम ईसवीयाब्दः। अतः ततः प्राक् अयं कविः स्यात् इति ज्ञायते। अवंती सुंदर कथानुसारेण भारविः अचलपुरनिवासिनः कौशिकगोत्रोत्पन्नस्य नारायणस्वामिनः पुत्रः आसीत्। तस्य नामान्तरमासीत् दामोदरः इति। पुनः सः विष्णुवर्धनस्य शोभारत्नमासीत् इत्यपि ज्ञायते। अस्य महाकाव्यस्य उपजीव्य ग्रन्थः अस्ति महाभारतम्। अस्मिन् महाकाव्ये किरतवेषधारिणा शिवेन सह अर्जुनस्य संग्रामः एव अस्य महाकाव्यस्य मूलभूतविषयः। अस्मिन् महाकाव्ये काव्ये 18 सर्गाः भवन्ति। तत्र 40 श्लोकाः सन्ति। अस्य महाकाव्यस्य प्रतिसर्गम् अन्तिमे श्लोके लक्ष्मी शब्द प्रयोगः अस्ति। अतः विद्वांसः लक्ष्म्यन्त महाकाव्यमिति नामकरणं कृतवन्तः। अस्य महाकाव्यस्य अंगिरसः अस्ति वीररसः। तत्र शृंगार रौद्र भयानक शान्तरसाः अंगरसाः भवन्ति। अस्य महाकाव्यस्य स्थायी भावः अस्ति उत्साहः, रीतिरस्ति पाञ्चाली वैदर्भी च, गुणः अस्ति प्रसादः माधुर्यञ्च। यद्यपि इदं महाकाव्यं महाभारतस्य वनपर्वणः प्रसङ्गम् अधिकृत्य लिखितमस्ति, तथापि महाभारतात् केचन भेदाः अत्र परिदृश्यन्ते। यथा महाभारते महर्षिः व्यासः पाशुपतास्त्राय युधिष्ठिरम् उपदिष्टवान्, युधिष्ठिरः अर्जुनम् उपदिष्टवान्। किन्तु अत्र महाकाव्ये महर्षिः व्यासः स्वयं अर्जुनम् उपदिष्टवान्, अर्जुनः तत् प्राप्त्यर्थं गतवान् इति अत्र एकः भेदः दृश्यते। पुनः महाभारते अर्जुनः स्वयमेव इन्द्रकीलपर्वतस्य शिखरम् आरूढवान्, किन्तु महाकाव्ये यक्षस्य मार्गदर्शनेन अर्जुनः आरूढवान् इति दृश्यते। पुनः महाभारते एवं प्रतिपादितमस्ति शिवगणैः सह अर्जुनस्य युद्धमासीत्, परन्तु अत्र महाकाव्ये शिवगणैः सह अर्जुनस्य युद्धम् अभवत्, परन्तु अन्तिमे शिवेन सह अपि अर्जुनस्य युद्धम् अभवत् इति प्रतिपादितमस्ति। इति एते भेदाः महाभारतात् अत्र महाकाव्ये परिलक्षिताः। अत्र सम्प्रति प्रथमसर्गे प्रतिपादिताः ये विषयाः तान् वक्ष्यामि। यथा प्रथमे सर्गे अस्ति युधिष्ठिरसमीपे द्वैतवने वर्णवेषधारी वनेचरः आगतः। तस्य मुखात् दुर्योधनस्य शासनकौशलं शृण्वन्ति युधिष्ठिरादयः। ततः युद्धार्थं युधिष्ठिरम् उत्तेजयति द्रौपदी इति प्रथमे सर्गे प्रतिपादिताः। द्वितीय सर्गे भीमसेनेन द्रौपदी वचसः प्रशंसापूर्वकं समर्थनं दृश्यते। ततः युधिष्ठिरः तौ सान्त्वयति। महर्षि व्यासस्य आगमनं च द्वितीय सर्गे दृश्यते। तृतीय सर्गे युद्धे जयलाभाय इन्द्रकीलशैले अर्जुनस्य तपश्चरणार्थं व्यासस्य उपदेशः, मार्गदर्शनार्थम् एकस्य गुह्यकस्य उपलक्षणं च, गमनकाले द्रौपद्याः अर्जुनं प्रति उपदेशवाक्यानि, यक्षेन सह अर्जुनस्य इन्द्रकीलम् अचलं प्रति प्रस्थानं च। चतुर्थ सर्गे शरद ऋतु आगमनेन क्षेत्रादीनां शोभावर्णनम्, अर्जुनस्य हिमालय दर्शनं च। पंचम सर्गे हिमालयस्य सौन्दर्यवर्णनं। षष्ठ सर्गे अर्जुनस्य इंद्रकील पर्वते आरोहण वर्णनम, पुनः तत्र तपश्चरणं वर्णितम्, अर्जुनस्य तपोभंगाय इंद्रेण अप्सरसां प्रेरणम। सप्तम सर्गे गंधर्वैः सह अप्सरसां इंद्रकील पर्वते विलासपूर्वकं गमनम्। अष्टमे सर्गे गंधर्वाणाम् अप्सरसां च कुसुम अवचयादि जलकेली वर्णनम। नवम सर्गे संध्या चंद्रोदय सूरत क्रीडा प्रभात वर्णनम दृश्यते। दशम सर्गे अर्जुनस्य प्रलोभनाय अप्सरसां विलासप्रदर्शनं तस्य नैष्फल्यं च। एकादश सर्गे वृद्ध विप्रवेशिना इंद्रेण सह अर्जुनस्य संवादः, परीक्षानन्तरम् अर्जुनस्य तपसि दृढनिष्ठादर्शनेन प्रसन्नस्य इन्द्रस्य स्वरूपदर्शनात् परं शिवपूजायै अर्जुनं प्रति उपदेशः। द्वादश सर्गे अर्जुनस्य शिवपूजा, धृतशूकररूपस्य
मूकदानवस्य च अर्जुनसमीपे प्रयाणं त्रयोदश सर्गे शिवस्य अर्जुनस्य च युगपक्षरप्रक्षेपेण अर्जुनहननार्थम् आगतस्य मूकदानवस्य वधः तच्छरीरात् शरग्रहणार्थम् उद्यतम् अर्जुनं प्रति शिवदूतकिरातस्य अधिक्षेपवचः चतुर्दश सर्गे किरातसेनया अंततः किरातपतिना शिवेन च सह अर्जुनस्य भीषणयुद्धवर्णनं पंचदश सर्गे किरातार्जुनयोः चित्रयुद्धवर्णनं षोडश सर्गे किरातपतेः समरकौशलदर्शनेन अर्जुनस्य चेतसि नानाविधाः वितर्काः उत्पन्नाः द्वयोः असाधारणभीषणयुद्धवर्णनं सप्तदश सर्गे किरातसेनया समम् अर्जुनस्य युद्धवर्णनं शंकरार्जुनयोः तुमुलसंग्रामवर्णनम् अष्टादश सर्गे पराजितस्य अर्जुनस्य दृढानिष्ठादर्शनेन प्रीतस्य शिवस्य तं प्रति सस्वरूपदर्शनदानम् एवञ्च शिवस्य अर्जुनाय पाशुपतास्त्रप्रदानं धनुर्वेदाध्यापनं च वर्णितम् अर्जुनाय इन्द्रादिदेवानां च स्वस्व अस्त्रप्रदानम् अन्ततः सफलमनोरथस्य अर्जुनस्य युधिष्ठिरसमीपे गमनम्। अत्र चरित्रचित्रणं युधिष्ठिरः विवेकी कुशलराजनीतिज्ञः धैर्यशीलश्च इति एवं रूपेण प्रतिपादितः। भीमसेनः बलप्रदर्शने अद्वितीयः शीघ्रकोपि इत्येवं रूपेण प्रतिपादितः। द्रौपदी स्वाभिमानिनी आहतसिंही इव इत्येवं रूपेण प्रतिपादितः। अर्जुनः संयमी धैर्यवान् योद्धा तपस्वी इत्येवं रूपेण प्रतिपादितः। अत्र छन्दोयोजनम् इंद्रवज्र उपेन्द्रवज्र इत्यादीनां प्रसिद्धछन्दसां यथा प्रयोगः दृश्यते तथैव औपछन्दसिकः अपरवक्त्रः इत्यादीनाम् अप्रसिद्धछन्दसामपि प्रयोगः दृश्यते। अस्य महाकवेः प्रियं छन्दः आसीत् वंशस्थछन्दः। पञ्चमसर्गे औपछन्दसिकः क्षमा प्रमिताक्षरा प्रभा रथोद्धता इत्यादीनां बहूनां छन्दसां प्रयोगः दृश्यते। चित्रकाव्यस्य ऐन्द्रजालिकः भारविः इति सर्वेषां सम्मतिः। प्राधान्येन पंचदश सर्गे किरातार्जुनयोः युद्धस्य भीषणत्वं प्रकटयितुम् एव अनेन चित्रकाव्यस्य बन्धनं कृतमस्ति। चित्रकाव्यं द्विविधं भवति, शब्दचित्रं पुनः अर्थचित्रम्। अत्र ग्रन्थकारेण भारविना शब्दचित्र इत्यस्य आश्रयणं कृतमस्ति। तत्र प्रथमम् उदाहरणमस्ति एकाक्षरपदः। तस्य उदाहरणमस्ति ससासिः सासुसुः सासौ यया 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 ययः ललो लीलां ललो ललः शशि शशि शुशि शशन्। अस्य श्लोकस्य सामान्य अर्थः अस्ति हस्ते अशिं बाणं धनुः च स्वीकृत्य अर्जुनः शोभते। अयम् अर्जुनः गजसुवर्णादेः विविधसम्पदः प्रदायकं भाग्यम् अधिगतः अस्ति। सः अलोलः अचञ्चलः सन् शशीशस्य शिशोः स्कन्धस्य ईर्ष्याप्लदं प्लूतगतिं कृतवान्। एकस्मिन् श्लोके चत्वारः पादाः भवन्ति। यदि एकस्मिन् पादे एकमेव अक्षरं भवति अर्थात् एकस्य एव अक्षरस्य प्रयोगेन एकः पादः रचितः स्यात् तादृशः श्लोकः एकाक्षरपदः इति उच्यते। अत्र प्रथमपादे केवलं सकारेण सः पादः रचितः अस्ति। यथा स सासिः सासुसुः सासौ अत्र केवलं सकारः एव दृश्यते। द्वितीयपादः यकारेण रचितः यया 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 ययः इति द्वितीयपादः। तृतीयपादे लकारः एव दृश्यते ललो लीलां ललो ललः इति। चतुर्थपादे शकारः दृश्यते शशि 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 शशन् इति। अत्र प्रतिपदम् अर्थाः लिखिताः सन्ति, स्लाइड् मध्ये पश्यन्तु, तद् न उच्यते। ततः परमस्ति गोमूत्रिकाबन्धः। तस्य श्लोकः अस्ति नासूरोऽयं न वा नागो धरसंस्थो न राक्षसः न सुखोऽयं न वा भोगो धरणिस्थौ हि राजसः। अस्य श्लोकस्य सामान्यः अर्थः अस्ति हे प्रमथ अयं तपस्वी द्वैत्यः न वा नागः न पर्वताकारः राक्षसः परन्तु अयं पुरुषः भूतलवास्तव्यः रजोगुणी सुखसाध्यः उत्साहयुक्तः। अत्र श्लोके गोमूत्रिकाबन्धः प्रयुक्तः। गोः मूत्रं यथा वक्राकारेण पतति अत्रापि तथैव श्लोकबन्धः। यथा चित्रमस्ति पश्यतु,
पादस्य प्रथमवर्णः तस्य तेन सह तृतीयपादस्य द्वितीयः वर्णः पुनः प्रथमपादस्य तृतीयवर्णः पुनः तृतीयपादस्य चतुर्थः बन्धः वर्णः एवं क्रमेण यथा एवं इतः आरभ्यते चेत् ना सु ना सूरोयं न बा ना गौ ततः परम् एवमस्ति धरणी संस्थौ न राक्षसः एवं विपरीतक्रमेणापि कर्तुं शक्यते यथा इतः इतः आरभ्य चेत् नकारात् तृतीयपादस्य प्रथमवर्णात् आरभ्यते चेत् ना सु खोयं न न बा भोगो ध र निस्थौ हि राजसः एवं क्रमेण अयं श्लोकः रचितः अस्ति। ततः परमस्ति एकाक्षरः एकाक्षरः तस्य उदाहरणमस्ति ननो ननुन्नो नुन्नो नौ नाना नाना नना ननु नुन्नो नुन्नो ननुन्नेनो नाने नानुन् ननुन् ननुत् इत्येवम्। अस्य श्लोकस्य सामान्यः अर्थः एवमस्ति विविधमुखविशिष्टाः हे मनुष्याः यः निकृष्टेन पराजितः सः पुरुषः न भवति यः च स्वस्मात् निकृष्टस्य पीडाकरः सोऽपि पुरुषः न भवति यः अतिशयेन पीडितं पुनः पीडयति सः पुरुषः निश्चयेन पापकारी भवति। तस्मात् हे प्रमथाः युष्माभिः न पलायितव्यं। यदा अर्जुनेन शिवस्य अनुचराः प्रमाथाः ताडिताः भवन्ति तदा तान् उद्दिश्य इदम् अर्जुनस्य वाक्यमस्ति। एकाक्षरः यदि सम्पूर्णः श्लोकः एकेनैव अक्षरेण रचितः स्यात् तर्हि तादृशः श्लोकः एकाक्षरश्लोकः इति उच्यते। प्रकृते सम्पूर्णः श्लोकः नकारेण रचितः अस्ति। एकाक्षरपदश्लोकात् यत् पूर्वमुक्तमस्ति एकाक्षरपदश्लोकात् तत्र एकस्मिन् पदे एकः एव वर्णः आसीत् अत्र सम्पूर्णे श्लोके एकः एव वर्णः अस्ति। तत्र पूर्वं यथा द्रष्टुं शक्यते एकाक्षरपदे प्रथमपादे सकारः आसीत् द्वितीयपादे यकारः आसीत् तृतीयपादे लकारः चतुर्थपादे षकारः अत्र सम्पूर्णे श्लोके एव नकारः अस्ति एकः एव वर्णः ततः अयं भेदः। ततः परमस्ति प्रतिलोमानुलोमपादः तत्र अस्ति तस्य उदाहरणं बेत्रशाककुजे शैले लेशैजे कुकशात्रवे यात किं विदिशौ जेतुं तुञ्जेशौ दिवि किन्तया। अस्य श्लोकस्य सामान्य अर्थः एवमस्ति भवन्तः वंशवर्वर वृक्षैः संयुक्ताः शत्रुभिः दुर्वेद्याः सर्गेऽपि हिंसाजनने समर्थाः सर्गेऽपि दैत्यनिषूदने अर्हाः अस्मिन् क्षुद्रस्थाने क्षुद्रशत्रोः भित्त्या पलायनं भवत्सु न युज्यते। अत्र प्रतिलोमानुलोमपादः प्रयुक्तः। अस्य श्लोके आदितः अन्ततः वा समानः अर्थः प्रतिभाति। यथा यदि श्लोकं वामतः पठति चेदपि यः अर्थः या च अनुपूर्वीं प्राप्नोति सः एव अर्थः सा एव अनुपूर्वी दक्षिणतः पठ्यते चेदपि प्राप्यते। यथा बेत्रशाककुजे शैले लेशैजे कुकशात्रवे तथैव दक्षिणतः पठ्यते चेदपि बेत्रशाककुजे शैले लेशैजे कुकशात्रवे इति। तथैव उत्तरार्धेऽपि यात किं विदिशौ जेतुं तुञ्जेशौ दिवि किन्तया ततः दक्षिणतः पठ्यते चेदपि यात किं विदिशौ जेतुं दिवि किं यातया यात किं विदिशौ जेतुं तुञ्जेशौ दिवि किन्तया इति। ततः परमस्ति सर्वतो भद्रः। अस्य उदाहरणमस्ति देवकानि निकाबादे बाहि कास्व स्वकाहिव काकारेभ भरे काका निस्वभव्य व्यवस्विनी। अस्य श्लोकस्य सामान्य अर्थः एवमस्ति देवतानाम् उत्साहप्रदातारः युद्धे अश्वाः इव स्वयं कलहे निमग्नाः मदस्रावि गजघटकयुक्ताः हे काकवत् निन्दिताः पुरुषाः
सोत्साह निरुत्साह जनैः शोभमानाः हे सैनिकाः यूयं युद्धं कुरुत इति। अत्र सर्वतो भद्रः चित्रबन्ध्रः प्रयुक्तः। अत्र पद्ये दक्षिणतः वामतः च समानानि अक्षराणि प्रयुक्तानि। यथा देव तत्र आसीत् सम्पूर्णे श्लोके नाम पूर्वार्धे, अत्र पूर्वार्धे इति नास्ति, एकस्मिन् पादे इत्येव। देवकानि निकाबादे दक्षिणतः पठ्यते चेत् देवकानि निकाबादे, तथैव बाहिकास्वसुकाहिव बाहिकास्वसुकाहिव, काकारेभ भरे काका काकारेभ भरे काका, निस्वभव्य व्यवस्विनि निस्वभव्य भवस्विनि इत्येव अस्ति। ततः परमस्ति द्व्यक्षरः श्लोकः। तस्य उदाहरणमस्ति चार चंचुश्चिरारेचि चंचच्चीर रुचा रुचः चचार रुचिरश्चारु चारैराचार चंचुरः। अस्य श्लोकस्य सामान्यार्थः एवमस्ति विशेषगतिना विख्यातः चिराय शत्रुनाशकारी चंचल वल्कल कांत्या दीप्तिमान् सदाचार प्रवृत्ति गुणैः संचरण मुनिः सुंदरगत्या चलति। अत्र अनुप्रासः अस्ति, अनुप्रासः शब्दालङ्कारः। अत्र सम्पूर्णः श्लोकः वर्णद्वाभ्यां चकार रेफाभ्याम् एव रचितः अस्ति। सम्पूर्णश्लोके चकारः रेफा एव प्राप्यते, अन्ये वर्णाः न सन्ति, यथा चार चंचुश्चिरारेचि इति। ततः परमस्ति महायमकम्। तस्य उदाहरणमस्ति विकासमीयुर् जगतीशमार्गणा विकासमीयुर् जगतीशमार्गणाः विकासमीयुर् जगतीशमार्गणाः मार्गणा विकासमीयुर् जगतीशमार्गणाः। अत्रापि विसर्गः प्रथमे पादे तृतीये पादे विसर्गः अस्ति, तत् सन्धिवशात् न दृश्यते। अस्य श्लोकस्य सामान्य अर्थः प्रथमपादस्य अर्थः अस्ति जगतीशस्य अर्जुनस्य मार्गणाः बाणाः वितताः विस्तारं ययुः। ततः परमस्ति द्वितीयपादस्य अर्थः जगति ईशमार्गणाः शिवस्य बाणाः विषमगतिं प्राप्नुवन्। तृतीयपादस्य अर्थः अस्ति जगतीशाः दानवः तान् मारयन्ति जगतीशमारः दानवहन्तारः तेषां गणाः जगतीशमार्गणाः ते हर्षं प्राप्नुवन्। चतुर्थपादस्य अर्थः अस्ति जगतीशं दिदृक्षवः देवादयः विनां पक्षिणां गतिम् आकाशम् आगताः। अत्र महायमकमस्ति। अत्र संपूर्णे श्लोके एक प्रकारकः एव वर्णविन्यासक्रमः दृश्यते। एवं प्रतिभाति यत् एकस्य एव पदस्य चतुर्धा आवृत्तिः जाता, किन्तु प्रतिपदम् अर्थः भिन्नः अस्ति। अत्र पूर्वार्धयोः वर्णः तुल्यरूपः अस्ति। अत्र विकासमीयुर् जगतीशमार्गणा चतुर्षु अपि पादेषु अयमेव वर्णविन्यासक्रमः दृश्यते, तस्मात् महायमकम् इति उच्यते। एवं किरातार्जुनीयस्य 15 सर्गे बहूनि एवं उदाहरणानि सन्ति। अत्र मया दिङ्मात्रमेव एतेषाम् उद्धरणं कृतमस्ति। अधिकजिज्ञासवः तत् किरातार्जुनीय महाकाव्यस्य 15 सर्गं पठन्तु इति। तत्र ये श्लोकाः सन्ति ते सर्वेपि चित्तकाव्यस्य एव। ततः परमस्ति सूक्तयः। यद्यपि अस्मिन् महाकाव्ये बह्व्यः सूक्तयः सन्ति, तथापि अत्र मया काश्चन एव सूक्तयः संगृहीताः सन्ति। तत्र आदौ अस्ति हितं मनोहारी च दुर्लभं वचः। नाम अस्मिन् लोके हितं पुनः मनोहारी वचः दुर्लभम् अस्ति। नाम सत्यं पुनः प्रियम् एतादृशं वाक्यं सम्प्रति न लभ्यते। यत् सत्यं भवति तत् प्रियं न भवति, यत् प्रियं भवति तत् सत्यं न भवति। ततः परमस्ति वरं विरोधोऽपि समं महात्माभिः। महात्माभिः सह विरोधः वरमस्ति मूर्ख शत्रुपेक्षया मूर्ख मित्रापेक्षया। ततः परमस्ति अमर्षशून्येन जनस्य जन्तुना न जात हर्देन न विद्विषादरः। क्रोधरहितेन जनेन सह प्रेम अपि न कर्तव्यमस्ति, शत्रुता अपि न कर्तव्या अस्ति। यतः ततः आनन्दप्राप्तिः न भवति। यदि शत्रोः क्रोधः एव नास्ति तर्हि आनन्दः न प्राप्यते इति। ततः परमस्ति व्रजन्ति शत्रून् अवधूय निष्प्रियाः शमेन सिद्धिं मुनयो न बुभृतः। निष्प्रियाः मुनयः शत्रून् कामादीन् अवधूय तिरस्कृत्य शमेन शान्त्या
सिद्धिं प्राप्नुवन्ति न तु राजानः। ततः परमस्ति रम्याणां विकृतिरपि श्रियं तनोति। नाम ये पुरुषाः स्वभावतया एव रम्याः अस्ति तेषां विकृतिरपि सौन्दर्यमेव प्रकाशयति। ततः परमस्ति सा लक्ष्मी उपकुरुते यया परेषां। लक्ष्मी तामेव उपकुरुते यः परेषाम् उपकारं करोति। ततः परमस्ति व्रजन्ति ते मूढधियः पराभवं भवन्ति मायाविषु ये न मायिनः। मायाविषु नाम वञ्चकेषु ये न मायिनाः भवन्ति, नाम ये वञ्चकाः न भवन्ति ते शीघ्रमेव झटिति एव पराजयं प्राप्नुवन्ति। नाम शठं प्रति शाठ्यं। ये वञ्चकाः तान् प्रति वञ्चकव्यवहारः एव कर्तव्यः अस्ति। अस्य अस्य महाकाव्यस्य नाम किमर्थम् इदं महाकाव्यं रचितमस्ति तत् उच्यते। भारवेः महाकाव्यस्य मुख्यः ध्येयः देशस्य वीर्यहीनस्य सुप्तस्य क्षत्रियसमाजस्य जागरूकता। भारविः यस्मिन् काले महाकाव्यमिदं रचयन् आसीत् तदा शक हूण प्रभृति बहिर्देशशक्तिभिः अस्माकं मातृभूमि आक्रान्ता आसीत्। सामन्तीयराजानः व्यसने निमग्नाः आसन्। केवलं यशोवर्मणः पराक्रमेण हुणराजा मिहिरकुलः पराजितः जातः। एवं प्रतीयते यत् यशोवर्मणः पराक्रमं द्योतयितुम् एव अर्जुनस्य चरित्रचित्रणं कृतमस्ति। धन्यवादः।